श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 49 सर्गः। सीताया वचनं श्रुत्वा दशग्रीवः प्रतापवान् हस्ते हस्तं समाहत्य चकार सुमहद्वपुः। स मैथिलीं पुनर्वाक्यं बभाषे वाक्यकोविदः नोन्मत्तया श्रुतौ मन्ये मम वीर्यपराक्रमौ। उद्वहेयं भुजाभ्यान्तु मेदिनीमम्बरे स्थितः आपिबेयं समुद्रं च हन्यां मृत्युं रणे स्थितः। अर्कं रुन्ध्यां शरैः तीक्ष्णैः विभिन्द्यां हि महीतलं कामरूपिणमुन्मत्ते पश्य मां कामदं पतिम्। एवमुक्तवतस्तस्य सूर्यकल्पे शिखिप्रभे क्रुद्धस्य हरिपर्यन्ते रक्ते नेत्रे बभूवतुः। सद्यः सौम्यं परित्यज्य भिक्षुरूपं च सम्मतम् स्वं रूपं कालरूपाभं भेजे वैश्रवणानुजः। संरक्तनयनः श्रीमान् तप्तकाञ्चनभूषणः क्रोधेन महताविष्टः नीलजीमूतसन्निभः दशास्यः कार्मुकी बाणी बभूव क्षणदाचरः। स परिव्राजकच्छद्म महाकायो विहाय तत् प्रतिपद्य स्वकं रूपं रावणो राक्षसाधिपः। संरक्तनयनः क्रोधात् जीमूतनिचयप्रभः रक्ताम्बरधरः तस्थौ स्त्रीरत्नं प्रेक्ष्य मैथिलीम्। स तामसितकेशान्तां भास्करस्य प्रभामिव वसनाभरणोपेतां मैथिलीं रावणोऽब्रवीत्। त्रिषु लोकेषु विख्यातं यदि भर्तारमिच्छसि ममाश्रय वरारोहे तवाहं सदृशः पतिः। मां भजस्व चिराय त्वम् अहं श्लाघ्यः पतिस्तव नैव चाहं क्वचिद्भद्रे करिष्ये तव विप्रियम्। त्यज्यतां मानुषे भावः मयि भावः प्रणीयताम्। राज्याच्युतम् असिद्धार्थं रामं परिमितायुषं कैर्गुणैरनुरक्तासि मूढे पंडितमानिनी। यः स्त्रिया वचनाद्राज्यं विहाय स सुहृज्जनम् अस्मिन् व्याळानुचरिते वने चरति दुर्मतिः। इत्युक्त्वा मैथिलीं वाक्यं प्रियार्हां प्रियवादिनीं
अभिगम्य सुदुष्टात्मा राक्षसः काममोहितः जग्राह रावणः सीतां बुधाख्ये रोहिणीमिव। वामेन सीतां पद्माक्षीं मूर्धजेषु करेण सह ऊर्वोऽस्तु दक्षिणेनैव परिजग्राह पाणिना। तं दृष्ट्वा मृत्युसङ्काशं तीक्ष्णदंष्ट्रं महाभुजं प्राद्रवन् गिरिसङ्काशं भयार्ता वनदेवताः। स च मायामयो दिव्यः खरयुक्तः खरस्वनः प्रत्यदृश्यत हेमाङ्गः रावणस्य महारथः। ततस्तां परुषैर्वाक्यैः भर्त्सयन् स महास्वनः अङ्केनादाय वैदेहीं रथमारोपयत्तदा। सा गृहीता विचुक्रोश रावणेन यशस्विनी रामेति सीता दुःखार्ता रामं दूरगतं वने। तामकामां स कामार्तः पन्नगेन्द्रवधूमिव विवेष्टमानामादाय उत्पपाताथ रावणः। ततः सा राक्षसेन्द्रेण ह्रियमाणा विहाय सा भृशं चुक्रोशमत्तेव भ्रान्तचित्ता यथातुरा। हा लक्ष्मण महाबाहो गुरुचित्तप्रसादका ह्रियमाणां न जानीषे रक्षसा माममर्षिणा। जीवितं सुखमर्थांश्च धर्महेतोः परित्यजन् ह्रियमाणामधर्मेण मां राघव न पश्यसि। ननु नामाविनीतानां विनेतासि परन्तप कथमेवं विधं पापं न त्वं शास्सि हि रावणम्। ननु सद्यो विनीतस्य दृश्यते कर्मणः फलम् कालोऽप्यङ्गीभवत्यत्र सस्यानामिव पक्तये। त्वं कर्म कृतवानेतत् कालोपहितचेतनः जीवितान्तकरं घोरं रामाद्व्यसनमाप्नुहि। हन्तेदानीं सकामास्तु कैकेयी सह बान्धवैः ह्रिये यद्धर्मकामस्य धर्मपत्नी यशस्विनः। आमन्त्रये जनस्थाने कर्णिकारान् सुपुष्पितान् क्षिप्रं रामाय शंसध्वं सीतां हरति रावणः। माल्यवन्तं शिखरिणं वन्दे प्रस्रवणं गिरिं क्षिप्रं रामाय शंसत्वं सीतां हरति रावणः। हंससारससङ्घुष्टां वन्दे गोदावरीं नदीं क्षिप्रं रामाय शंसत्वं सीतां हरति रावणः। दैवतानि च यान्यस्मिन्
वने विविधपादपे नमस्करोम्यहं तेभ्यः भर्तुः शंसन्तु मां हृताम्। यानि कानिचिदप्यत्र सत्त्वानि निवसन्त्युता सर्वाणि शरणं यामि मृगपक्षिगणानपि। ह्रियमाणां प्रियां भर्तुः प्राणेभ्योऽपि गरीयसीं विवशापहृता सीता रावणेनेति शंसता। विदित्वा मां महाबाहुः अमुत्रापि महाबलः आनेष्यति पराक्रम्य वैवस्वतहृतामपि। सा तदा करुणावाचः विलपन्ती सुदुःखिता वनस्पतिगतं गृध्रं ददर्शायतलोचना। सा तमुद्वीक्ष्य शुश्रोणी रावणस्य वशं गता समाक्रन्दद्भयपरा दुःखोपहतया गिरा। जटायोपस्य मामद्य ह्रियमाणामनाथवत् अनेन राक्षसेन्द्रेण करुणं पापकर्मणा। नैष वारयितुं शक्यः तव क्रूरो निशाचरः सत्त्ववान् जितकासी च सायुधश्चैव दुर्मतिः। रामाय तु यथा तत्त्वं जटायो हरणं मम लक्ष्मणाय च तत्सर्वम् आख्यातव्यमशेषतः। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 49 सर्गः।